पतीनां पतये नमो नमः। कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिनां पतये नमो नमः। ककुभाय निषङ्गिणे सेनानां पतये नमो नमो। निषङ्गिण इषुधिपते तस्कराणां पतये नमो नमो। वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो। निचेरवे परिचरायारण्यानां पतये नमो नमः। सृगाविभ्योजिकागुं सद्भ्यो मुष्णतां पतये नमो नमो। सिमद्भ्यो नक्तं चरद्भ्य प्रकृन्तानां पतये नमो नमः। वैष्णेशिने गिरिचराय कुलञ्चानां पतये नमो नमः। इषुमद्भ्यो दन्वाविभ्यश्च वो नमो नमः। आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः। अयच्छभ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्युद्भ्यश्च वो नमो नमः। आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः। स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः। तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः। सभाभ्यः सभापतिभ्यश्च वो नमो नमः। अश्वेभ्यो अश्वपतिभ्यश्च।